आरभामहे वा? आं भगिनि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लवी जनवल्लभं, जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। नमः सर्वेभ्यः। वयं यादवा नमः सर्वेभ्यः। यादवाभ्युदयः इति महाकाव्ये एकसप्ततितमः श्लोकः अद्य पठनाय विद्यते। अत्र पुनः देवाः तं ददृशुः इति एव अनुवर्तते। कीदृशं भगवन्तं ते देवाः ददृशुः इति आयुधैः सहितः भगवान्, पुनः आभरणैः शोभमानः भगवान्, गुणीभूताभरणः भगवान् इत्युक्ते अवयवशोभा तथा राराजते यत् आभरणानां शोभा किञ्चित् तेषाम् अवयवशोभायाः अपेक्षया आभरणशोभा गुणीभूता भवति इत्यादिकं वयं क्रमेण पश्यन्तः अग्रे एकसप्ततितमं श्लोकं प्रति अत्र अद्य आगताः। अत्र भगवतः देहकान्ति दिव्यमङ्गलविग्रहस्य कान्तिः नीलवर्णः, तस्य आभा, तत्तेजः, तस्य वर्णनम् अस्मिन् श्लोके भवति। श्लोकं पठामः। स्वकान्तिजलधेरन्तः सिद्धः संहननं स्वतः महिम्ना जातवैचित्र्यम् महानीलमिवोदितम् स्वकान्तिजलधेरन्तः सिद्धसंहननं स्वतः महिम्ना जातवैचित्र्यं महानीलमिवोदितम् इति श्लोकः। पदच्छेदः स्वकान्तिजलधेः अन्तः सिद्धसंहननं स्वतः महिम्ना जातवैचित्र्यं महानीलम् इव उदितम्। ते देवाः तदृशुः इति अनुवर्तते पूर्वतन श्लोकेभ्यः। कीदृशं तं ते देवाः ददृशुः दृष्टवन्तः? सिद्धसंहननं। कथं सिद्धसंहननं? स्वतः स्वेच्छया
पुनः कीदृशं तं भगवन्तं देवाः ददृशुः जातवैचित्र्यं तं केन महिम्ना स्वमहिम्ना इति अत्र अध्याह्रियते। कथमिव ददृशुः उदितं महानीलम् इव। कुत्र अन्तः अन्तः नाम समुद्रमध्ये। कस्य अन्तः स्वकान्तिजलधेः। इदानीम् अन्वयवाक्यम् इत्थं भवति स्वकान्तिजलधेः अन्तः स्वतः सिद्धसंहननं महिम्ना जातवैचित्र्यम् उदितं महानीलम् इव देवाः तं विष्णुं ददृशुः। प्रतिपदार्थं पश्यामः। स्वकान्तिजलधेः। कान्तिः नाम आभा, तेजः, प्रकाशः। स्वप्रकाशः एव समुद्रः। भगवतः प्रकाशः एव परितः विद्यमान नीलसमुद्रः। अत्र उत्प्रेक्षणमस्ति कवेः। तथैव वयमपि अस्माकं कल्पनां कुर्मः चेत् वयं सम्यक् एतस्य अनुभवं कर्तुं शक्नुमः। स्वतेजः एव समुद्रः। तस्य जलधेः इति षष्ठी अत्र। अन्तः नाम मध्ये। स्वतः स्वेच्छया स्वाधीनतया। तन्नाम कर्माद्यनधीनतया। कर्मणां तत्र अधीनत्वं नास्ति। स्वतन्त्रतया स्वाधीनतया स्वेच्छया सिद्धसंहननं सम्पन्नशरीरं सम्पन्नवपुषं सम्पन्नं वपुः यस्य अत्र तथा बहुव्रीहिः भवति। सिद्धसंहननं संहननं नाम शरीरं महिम्ना महात्म्येन अत्र तृतीया जातवैचित्र्यं संपन्न अवयव वैचित्र्यं प्राप्त अथवा क्लुप्त अवयव शोभा तद्वैचित्र्यं तद्वैशिष्ट्यं सौन्दर्यं चित्रम् इति सुन्दरम् अपि भवति। तर्हि अवयवानां सौन्दर्यम् उदितं महानीलम् इव उद्भूतं समुद्रतः उद्भूतं इन्द्रनीलमणिविशेषम् इव तं देवाः ददृशुः इति। अस्य तात्पर्यं प्रथमम् अवगच्छामः। ततः परं वयं विशेषांशान् पश्यामः। स्वप्रकाशरूपसमुद्रमध्ये भगवतः इदानीम् एवं वयं कल्पनां कर्तुं शक्नुमः। मणिः भवति, मणिं परितः प्रकाशः भवति किल, तथा भगवतः विग्रहः अस्ति, तत्परितः विद्यमान कान्तिः एव समुद्रः। एवं यदि भावयामः तर्हि स्वप्रकाशरूपसमुद्रमध्ये भगवतः प्रकाशः एव समुद्रः। तन्मध्ये अत्र उक्तं किल स्वतः इति। तस्य अर्थः आत्ममायया। भगवान् श्रीमद्भगवद्गीतायां वदति सम्भवामि आत्ममायया आत्मानं सृजाम्यहम् इति। अन्येषां भूतानां सृष्टिः कर्मवशात् भवति, कर्मणः आधारेण भवति। भगवतः स्वेच्छया भवति, स्वतः भवति, कमपि अवलम्ब्य न भवति। तर्हि आत्ममायया
कर्मादि अनधीनतया क्लिप्त दिव्यरूपः स्वीकृत दिव्यरूपः सन् पुनः अत्र एकम् एतत् पदम् उक्तमासीत् यत् स्वमहिम्ना जातवैचित्र्यं महिमा इत्युक्ते अत्र शक्तिः इति स्वीकर्तुं शक्नुमः स्वशक्तिमात्रायत्त अपूर्व करचरणादि अवयवशोभी सन् भगवतः अवयवानां शोभा भगवतः शक्तिमाश्रित्य एव भवति अन्यत् किमपि आश्रित्य न भवति स्वशक्तिमात्रायत्त आयत्त नाम तत्र तद् अवलम्ब्य भवति अपूर्व करचरणादि अवयवशोभी सन् भगवान् विष्णुः आविरभूत् तद् अत्र उत्प्रेक्षणं करोति कविवरः कथम् इव समुद्रोद्भूतं भासमानम् इन्द्रनीलमणिम् इव तम् अद्भुतरूपं विष्णुं देवाः ददृशुः यथा इन्द्रनीलमणिः समुद्रे जायते तत्र उद्भवति तथा भगवान् इन्द्रनीलमणिः इव तत्र शोभमानः दृष्टः तैः विशेषांशाः केचन सन्ति अस्मिन् श्लोके पश्यामः प्रथमं स्वतः सिद्धसंहननम् इति अस्ति अत्र आदौ एव उक्तं किल अचो अजोऽपि सन् अव्ययात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वाम् अधिष्ठाय संभवामि आत्ममायया स्वतः इति पदस्य एतद् आत्ममायया संभवामि इति व्याख्यानं भवितुम् अर्हति कर्माधीनतया न इति संहननं संहन्यते इति संहननं कलेवरं गात्रं वपुः संहननं शरीरं वर्ष्म विग्रहः कायः देहः इति एतानि पदानि शरीरस्य पुनः स्त्रीलिङ्गे मूर्तिः तनुः तनूः इति पदानि अपि शरीरस्य पर्याय पदानि अमरकोशे अस्ति मनुष्यवर्गे अत्र आङ्ग्लभाषायां वक्तव्यं चेत् पुट् क्लोज्ली टुगेदर् इति संहननम् अङ्गानां विन्यासः शरीर अवयवानां तथा क्रमेण विन्यासः उदितं नीलमणिम् इव इति महानीलमणिः अपि जलधिमध्ये समुद्रमध्ये सिद्ध्यति इति भावः तथा भगवान् अपि समुद्रमध्ये दर्शनं प्रायच्छत् अत्र अवलोकनीयः विषयः कः अत्र अलङ्कारे विग्रहकान्तिः जलधिः इव अस्ति विग्रहस्य कान्तिः जलधिः इव समुद्रः इव विग्रहः तदन्तर्गत विचित्र नीलमणिः इव मणिं परितः कान्तिः भवति तथा भगवन्तं परितः नीलसमुद्रः अस्ति इति उत्प्रेक्षणम् अत्र क्रियते पुनः बहूनि स्तोत्राणि श्लोकाः सन्ति यत्र भगवतः नील आभायाः वर्णनं कविभिः भक्तैः क्रियते अत्र केचन उद्धृताः सन्ति स्वयं स्वामी वेदान्तदेशिकः गोपालविंशतिः इत्यस्मिन् स्तोत्रे हरिनीलशिलाविभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे इति वदति हरिनीलशिलाविभङ्गनीलाः नीलशिलाः ब्लू डायमंड इति इव भगवान् शोभते शोभमानः मह्यं दर्शनं प्रयच्छतु मम अन्तिमप्रयाणे इति प्रार्थना पुनः विष्णुसहस्रनाम स्तोत्रस्य ध्याने वयं जानीमः
विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं मेघवर्णम् अत्रापि नीलत्वं श्री बालमुकुन्दाष्टके इन्दीवर श्यामल कोमल अङ्गं श्यामल कृष्ण नील एतत् सर्वं पर्यायपदानि एव नील इत्युक्ते अत्र करुत्तनीलम् इति तमिळ् भाषायां वदामः तथा डीप् ब्लू तर्हि तद् कृष्णवर्णः इव एव भवति पुनः वेङ्कटाचलमाहात्म्य स्तोत्रे नीलजीमूतसङ्काशं पीताम्बरतडिद्वृतम् इति अस्ति जीमूत नाम मेघः पुनः मुकुन्दमालायां जयतु जयतु मेघश्यामलकोमलाङ्गः जयतु जयतु पृथ्वी भारनाशो मुकुन्दः इति मेघश्यामल कोमलाङ्गः इति वर्णनं करोति अत्र कुलशेखर आಳ್वार् नारायणीयस्तोत्रे अन्तिम दशकेषु आपाद केशान्तवर्णनं भवति तत्र शङ्खारिवारिज गदा परिभासितेन मेघासितेन परिलेसित सूतिगेः भगवतः क्षम्यताम् एतत्तु कृष्णजनन सन्दर्भे भवति आपादकेशान्तवर्णने न कृष्णजननं यदा भवति कुत्र भवति सूतिगेः प्रसूतिगृहे तत्र कारागृहे एव सः लसति स्म मेघ असितेन असित नाम कृष्ण कृष्णवर्ण मेघः इव श्यामः तादृशः सः प्रादुरभूत् आविरभूत् शङ्ख अरि अरि नाम चक्रम् अनन्तरं शङ्ख अरि वारिज पद्म गदा शङ्खचक्र गदा पद्म धरः सन् मेघासितेन परिलेसित सूतिगृहे इति वर्णयति अत्र एवं बहुत्र वर्णनम् एवं भवति श्रियः महालक्ष्म्याः वर्णने अपि उच्यते नीलमेघमध्यगता विद्युल्लता इव भासते श्रीः इति नीलमेघानां मध्ये विद्युल्लता इव भासते देवी इति अतः भगवत् शरीरं स्वमाहात्म्य महिमायत्तं जीवानां शरीरं तु कर्मायत्तम् इति भेदः अत्र स्पष्टः अस्ति पदविवरणं पश्यामः स्वकान्तिजलधेः स्वस्य कान्तिः स्वकान्तिः जलधिः इति पदस्य विवरणं भवति जलानि अस्मिन् धीयन्ते इति जलधिः स्वकान्तिः एव जलधिः स्वकान्तिजलधिः तस्य स्वकान्तिजलधेः सिद्धसंहननं सिद्धं संहननं यस्य सः सिद्धसंहननः तं संहननम् इति तु नपुंसकलिङ्गपदमेव किन्तु अत्र बहुव्रीहिः अस्ति अतः सिद्धसंहननः भगवान् तं सिद्धसंहननं महिम्ना इति महिमन् शब्दः नकारान्तः पुल्लिङ्गः महिमन् शब्दः तृतीया एकवचनं जातवैचित्र्यं विचित्रस्य भावः वैचित्र्यं जातं वैचित्र्यं यस्य सः जातवैचित्र्यः तम् उदितं महानीलम् इव इति अस्ति किल उदितम् उत् उपसर्गपूर्वक इड्गतौ धातुः तप्रत्ययान्तं रूपम् अकारान्तः पुल्लिङ्गः उदितशब्दः द्वितीया विभक्तिः एकवचनं महानीलं नीलः इति मणिविशेषः सफायर् इति वदामः महान् च असौ नीलः च महानीलः तम् अत्र अस्मिन् श्लोके भगवतः महानीलमणिरूपेण उत्प्रेक्षणात्
उत्प्रेक्षालङ्कारः। एकवारं श्लोकं पठामः। स्वकान्तिजलधेरन्तःसिद्धसंहननं स्वतः महिम्ना जातवैचित्र्यं महानीलमिवोदितम्। अधुना गतवर्गे अस्माभिः पठितस्य अलङ्कारस्य पुनस्मारणम् इतोपि किञ्चित् विवरणं। नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि